अठ दश इतिर गजेन्द्रमोक्षद्रदुमन पांड्यखंडाधिराजस्तोभक्ता चंदनाद्रौ कदाचिवेवाया मग्नधीरालुलोक नैवागस्तमा काम कुंभोदूतिद स्तब्धात्मा हस्ति भूय भजेति शप्त्वाधैनं प्रत्यगाद् सोऽपि लेभे हस्तीन्द्रत्वं तुल्स्मृतिव्यक्तिधन्यं दुग्धाम्बोधेर्मध्यभाजित्रिकूटे क्रीडन् शैले युधभोयं वशाभि सर्वाञ्जन्तूनत्यवर्तिष्ठशक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभ स्वेन स्थेम्नादिव्यदेशत्वशक्त्या सोऽयं खेदानप्रजानन् कदाचित् शैलप्रान्ते घर्मदान्तः सरस्यां युधै सार्धं त्वत्प्रणुन्नोभिरेमे हूहुस्तावद्देवलस्याभिशापाद्ग्राही भूतस्तज्जले वर्तमानजग्राहिनं हस्तिनं पाददेशे शान्त्यर्धं हि श्रान्तिदोसि स्वकानां त्वल्सेवाया वैभवाद् दुर्निरोधं युध्यन्तं तं वल्सराणां सहस्रं प्राप्ते काले त्वत्पदैकाग्र्यसिद्ध्यै नक्राक्रान्दं हस्तिवर्यं व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः पुण्डरीगै पुण्डरीगैसमर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं श्रोत्रश्रेष्ठं स्वनुगादिपरात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्थं ब्रह्मेशादेर्नाहमित्यप्रयाते सर्वात्मा भूर गुण्याराक्ष्यूढ़ प्रेक्षि तो भूरस्ता हस्तीन्द्रम तम हस्तपत्न धृत्वा चक्रेण नक्रवर्य व्यदारी गें मुक्तचापे सहस्तील सारूप्यम प्राप्य दीप्य दे स्म एतद्वृत्तं त्वां च मां च प्रगेयो गायेत् सोऽयं भूयसे श्रेयसे स्याद् इत्युक्त्वैनं तेन सार्धं गदस्त्वं धिष्ण्यं विष्णो पाहिवादालयेश श्रीनारायणाखिलगुरो भगवन्नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गो sleep on